जातवेदो महावह तां महावह जातवेदो लक्ष्मीमदपगामिनी यस्यां हिरण्यं प्रमोदं गावो दास्योश्वा विन्देयं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् जातवेदसे सुतमा सोमपदाति यतो नितः निवेदः सनः परिषदति दुर्गाणि विश्वाहावेव सिन्धुन्दुरिकाग्निः तामग्निवर्णान्यपसाज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अस्ते त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूष्णपृथ्वी बहुलान दुर्गे भवातोकाय गणयाय शन्योः विश्वानिनो दुर्गः जातवेदस्सिद्धुन्ननामादिविदादिपर्षि अग्ने अत्रिवं मनसा गृहाणोऽस्माकं बोध्यपिता तनूनाम् पुनरादितमुसहमानमुग्रमग्निमुहुमेन परमान् सतस्थात् सनः परिषदति दुर्गाणि विश्वाक्षामन्देवो अतिदुरिताद्यग्निः पद्मोषि कवीर्यो अध्वरेषु सदाच्चहोतानव्यश्च सत्सि स्वाञ्चारण्ये तनुवं विप्रयस्वास्मभ्यञ्च सौभगमायजस्व गोभिर्जुष्टमजुजोनिषिक्तन्तवेन्द्रविष्णोरनुसञ्चदेम पृष्ठमभिसंवसानो वैष्णवी लोकमिहमादयन्ता कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् शंभो शंकर हर हर महादेव शंभो शंकर ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय शंभो शंकर ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय